अस्तु मान्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानिगे वसवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद् पठितं तद् एकवारं स्मरामः। वयं तावत् अमरकोशः इत्याख्यस्य ग्रन्थस्य स्वर्गवर्गस्य प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। अस्माकं क्रमे चतुस्त्रिंशः पाठः गतपाठः प्रवृत्तः अभूत्। तत्र शिवस्य जटाबन्धस्य एकं नाम पठितं, कपर्दोस्य जटाजूटः इति। ततः परं शिवधनुषः नाम द्वयं पठितं, पिनाकः अजगबन्धनुः इति। ततः शिवस्य तत्र अनुचराणामपि नामद्वयम्, प्रमथाः स्युः पारिषदाः इति। ततः लोकमातरः भवन्ति ब्राह्म्यादयः, तद्विषये उक्तं ब्राह्मीत्याद्यास्तु मातरः इति। तर्हि ताः काः इति चेत् अमरकोशे प्रक्षिप्तश्लोकेषु श्लोकद्वये प्रक्षिप्तश्लोकद्वये तासां नामानि अपि ज्ञातानि, यथा ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तथेन्द्राणि चामुण्डा लोकमातरः, इमाः लोकमातरः भवन्ति इति पठितम्। एषः चतुस्त्रिंशः पाठः अस्माकं क्रमे सम्पन्नः जातः। अधुना तावत् अस्मत्क्रमे अग्रिमः पाठः आरब्धः भवति। पञ्चत्रिंशः पाठः स्वर्गवर्गस्य आरब्धः भवति। तत्र अणिमादयः अष्टसिद्धयः वर्तन्ते। तासाम् अष्टसिद्धीनां त्रीणि नामानि भवन्ति। नाम अणिमादयः अष्टसिद्धयः, तासां कृते अष्टानां सिद्धीनां कृते तत्र विभूतिः इत्यपि उच्यते, भूतिः इत्यपि उच्यते, ऐश्वर्यम् इत्यपि उच्यते। ताः अणिमादयः सिद्धयः विभूतिः अथवा विभूतयः इत्यपि वदामः, भूतयः इत्यपि वदामः, ऐश्वर्यम् इत्यपि वदामः। यद्यपि तेषाम् अवान्तरभेददृष्ट्या नामानि भिन्नानि। तानि नामानि वयं प्रक्षिप्तश्लोकमाध्यमेन द्रक्ष्यामः। सद्यस्तावत् तत्र नामत्रयम् अत्र अणिमादीनां यदुक्तं तद्विषये किञ्चित् पश्यामः। क्षणमेकम्। विभूतिः, एकक्षणं लेखनीं स्वीकरोमि, वर्णलेखनीं स्वीकरोमि। आ, ओहो, अस्तु। हम्म। आम्, विभूतिः इति अस्ति। तर्हि तत्र भवनं भूतिः इति उच्यते आदौ। भूधातोः ल्युट् प्रत्यये भवनम् इति सिद्ध्यति। भावे ल्युट्, क्तिन् प्रत्ययः अपि भावे एव भवति। स्त्रियां क्तिन् इत्यनेन, नाम भूधातोः क्तिन् प्रत्ययः भवति, तस्य ति इति अवशिष्यते। धातोः गुणः तु न भवति क्तिनः कित् कारणात्, अतः भूतिः इति सिद्धं भवति। तत्र वि उपसर्गः योज्यते यदि, तर्हि विशिष्टा भूतिः विभूतिः इति।
तत्र भूतिर्भस्मनि सम्पत्तौ हस्तिशृङ्गारयोः स्त्रियाम् एवमन्येऽपि अर्थाः दृश्यन्ते। मांसपाकविशेषोत्पातयोः अपि, नाम मांसपाकार्थे विशेषः कश्चन उत्पातः यदि भवति तस्मिन् अर्थेपि भूतिशब्दः दृश्यते। परन्तु वि उपसर्गपूर्वकतया भूधातोः क्तिन् प्रत्ययः तु, क्तिन् प्रत्ययः यः विधीयते सः अणिमादीनाम् अष्टानां सिद्धीनाम् अर्थे प्रयुज्यते इत्यपि अस्ति। विभूतिरिति कथनम् अन्यप्राप्तिनिवृत्त्यर्थम् इति। अन्यविधस्य अर्थस्य अत्र प्राप्तिः न भवति, अतः वि उपसर्गपूर्वकः अत्र उक्तः, तेन सिद्धिविशेषाणाम् एव अत्र ग्रहणं वि उपसर्गपूर्वकात् भूति इति शब्दात् भवति इति अभिप्रायः। अस्तु, तर्हि विभूतिः नाम अष्टसिद्धिप्रकारः अथवा अष्टसिद्धयः विभूतयः इति। अष्टसिद्धीनाम् अपरमपि नाम आम्, भूतिः अपि ज्ञातं खलु, विभूतिः अपि ज्ञातम्। अस्तु, भूतिः साधितं चेत् विभूतिः, विभूति इत्यत्र तु वि उपसर्गः एव योजनीयः, अतः एतद्द्वयमपि सिद्धं भवति। अणिमादीनाम् अष्टसिद्धीनाम् अर्थे एव विभूतिः इत्यपि अस्ति, भूतिः इत्यपि अस्ति इति। अग्रिमं भवति ऐश्वर्यं, तृतीयं नाम ऐश्वर्यं। तत्र कथयति ईश्वरस्य भावः। तर्हि तत्र ईश्वरशब्दः यः अस्ति तत्रापि प्रकृतिप्रत्ययः अस्ति एव। स्थेषभः सपि स कसो वरच् इति किञ्चन सूत्रम् अस्ति। तेन सूत्रेण ईशधातोः वरच प्रत्ययं कृत्वा ईश्वरशब्दः सिद्धः भवति। अतः ईश्वरस्य भावः इत्यस्मिन् अर्थे गुणवचनब्राह्मणादिभ्यः कर्मणि च अनेन सूत्रेण श्ञै इति प्रत्ययः भवति। श्ञयः य अवशिष्यते, शकारस्य इति संज्ञा भवति, ञित् अस्ति, ञकारस्य अपि इति संज्ञया लोपः भवति, ततः प्रकृते आ, आदिवृद्धिः जायते। पद्धितेष्वचामादेः इत्यनेन ईकारस्य स्थाने ऐ इति आगच्छति। ऐश्वर य, यस्य इति चैत्यनेन रेफोत्तरवर्तिनः अकारस्य लोपः भवति। ऐश्वर्य ऐश्वर्य इति रूपं तत्र सिद्धं भवति। एवम् अस्ति अत्र कश्चन विशेषः। हा, तर्हि अणिमादिकम् अष्टधा नाम अणिमादयः वर्तन्ते, ताः अष्टधा नाम अष्टप्रकारकाः वर्तन्ते इति। ते अष्टप्रकाराः तु अमरकोशस्य मूले न परिगणिताः, परन्तु अमरकोशस्य प्रक्षिप्तश्लोकेषु परिगणिताः। अमरकोशे प्रक्षिप्तश्लोकाः अपि सन्ति इति गते पाठे एव मया किञ्चित् उक्तं, परन्तु अग्रे आगमिष्यति तथा तथा। प्रक्षिप्तः नाम पश्चात् केनचन ते श्लोकाः तत्र आनीय मिश्रिताः, वस्तुतः अमरकारेण तु ते न रचिताः इति। तस्मिन्नेव यथा एतत् अस्ति, अत्र पश्यन्तु, प्रक्षिप्तश्लोकः एकः दत्तः अस्ति। अणिमा लघिमा प्राप्तिः प्राकाम्यं महिमा तथा इति। एतदेव प्रकारान्तरेण एवमपि श्रूयते। अणिमा महिमा चैव गरिमा लघिमा तथा प्राप्तिः प्राकाम्यम् ईशित्वं वशित्वं च अष्टसिद्धयः इति। तर्हि प्रथमा सिद्धिः अणिमा, अणिमा पुल्लिङ्गे भवति, नाम अणुवत् लाघवं प्राप्नोति तत्र यः एतां सिद्धिं प्राप्तवान् भवति। महिमा, तस्य नाम सर्वत्र यशः भवति, महत्त्वं भवति। गरिमा नाम सः गुरुत्वमपि प्राप्नोति, गुरुत्वं नाम विशालत्वं। लघिमा लघुरूपमपि प्राप्नोति। प्राप्तिः नाम कस्यचिदपि प्राप्तिः तस्य असाध्या न भवति, सः साधकः यत्किमपि प्राप्तुं शक्नोति। ततः अस्ति प्राकाम्यं नाम निश्चयेन सः यत् इच्छति तत् कर्तुं शक्नोति।
ईशित्वं नाम स्वामित्वं तस्य सर्वत्र भवितुमर्हति। वशित्वं कमपि सः स्ववशे कर्तुं शक्नोति। एवम् अष्टौ सिद्धयः वर्तन्ते। अस्माकं ब्रह्मचारिवर्यः आञ्जनेयः, भगवान् आञ्जनेयः अ, आभिः अष्टभिः सिद्धिभिः युक्तः अस्ति आसीत् वा इति काचित् अवधारणा अ, अथवा इतिहासः अस्माकम् अस्ति। अतएव गोस्वामी तुलसीदासमहोदयः कथयति, अष्टसिद्धिनव निधि के दाता, असवर दीन जानकी माता। राम रसायन तुम्हारे पासा, सदा रहो रघुपति के दासा। इति हनुमान चालीसायां तत्र अष्टसिद्धि अष्टसिद्धिमान् अस्माकम् आञ्जनेयः वर्तते इति अ, कविवरेण्याः तुलसीदासवर्याः प्रतिपादयन्ति। अस्तु। ततः हा अत्र एवमेव अस्ति, मूले अणिमादयः सिद्धयः नोक्ताः, अतः तत्र मया प्रक्षिप्तश्लोकांशान् पुरस्कृत्य किञ्चित् उक्तम्। अस्यां टीकायां सर्वेपि प्रक्षिप्तश्लोकाः क्रमशः मया न दृश्यन्ते, परन्तु मम सविधे तत्र अ, एकः पाठः अन्यः अस्ति, नाम हार्ड् बुक् अस्ति एकं स्थूलपुस्तकं, प्रकाशनं चौखम्बातः एव अस्ति। तत्र एतत् श्लोकद्वयं किञ्चित् पाठभेदेन अस्ति। अत्रापि अस्ति वस्तुतः, पश्यन्तु। अणिमा लघिमा प्राप्तिः प्राकाम्यं महिमा, तथा एकः श्लोकस्य अर्धभागः एतावान् अस्ति। ईशिता वशिता चैव तथा कामावशायिता। एवं प्रक्षिप्तश्लोकेषु अपि पाठभेदः पर्याप्तः दृश्यते। मम सविधे श्लोकद्वयं यदस्ति तदपि शृण्वन्तु। अत्र प्रदत्तं श्लोकद्वयं यदस्ति तयोः मध्ये भेदं च पश्यन्तु। अहं मम सविधे स्थूलपुस्तके श्लोकद्वयमेवं पठामि। अणिमा महिमा चैव गरिमा लघिमा तथा, प्राप्तिः प्राकाम्यमीशित्वं वशित्वं चाष्टसिद्धयः इति। अन्तर्भावः तु भवत्येव अष्टानां सिद्धीनामपि। एतत् अत्र विद्यमानं श्लोकद्वयं प्रक्षिप्तं यदस्ति तत् वा स्वीकुर्वन्तु, अथवा पाठभेदेन वा स्वीकुर्वन्तु इति अस्ति विषयः। समीचीनम्। अग्रे अष्टधा नाम अष्टप्रकारकाः सङ्ख्यायाः विधार्थे धा अनेन सूत्रेण सङ्ख्यावाचकात् शब्दात् धा प्रत्ययः भवति, अव्ययम् एतत् भवति इति। एवमस्ति। इदानीम् अग्रे तत्र शिवस्य पत्नी पार्वती, तस्याः सप्तदश नामानि पठनीयानि वर्तन्ते। तत्र श्लोकार्धं पठितवन्तः, श्लोकार्धम् इतोपि पश्यामः, यत्र शिवपत्न्याः नामानि उक्तानि वर्तन्ते। उमा कात्यायनी गौरी काली हैमवतीश्वरा इति। हम्म? अतः तत्र प्रथमं नाम भवति उमा इति। उमा शब्दस्य व्युत्पत्तिं पश्यामः। ओः उ शब्दः महेशस्य कृते प्रयुज्यते, शम्भोः कृते प्रयुज्यते। शिवस्य एकं नाम उहु इत्यपि भवति, गुरुशब्दवत् रूपाणि भवन्ति। उहु अवः, उम् ऊ ऊन् एव रूपाणि भवन्ति। एवं तर्हि ओः अर्थात् महेशस्य मा, मा अर्थात् लक्ष्मीः। महेशस्य लक्ष्मीः सा वर्तते गृहे। क्षम्यताम्, एकक्षणम्। श्रूयते वा मान्याः?
श्रूयते महोदय। आम्। तर्हि गृहे या स्नुषा भवति या पत्नी भवति अथवा तस्याः सा लक्ष्मीरूपा इति उच्यते खलु। अतः अ, सर्वोऽपि पुरुषः स्वकीयां भार्यां नाम सनातनपरम्परायां लक्ष्मीत्वेन मन्यते। अत एव वधूप्रवेशादौ बह्व्यः तादृश्यः परम्पराः भवन्ति, यथा तस्याः पादेन धान्यविकीर्णं, धान्यस्य विकरणम्, अथ तस्याः पादचिह्नानां हस्तचिह्नानां गृहे सर्वत्र स्थापनं, नाम एषा लक्ष्मीरूपा अस्ति। अस्याः आगमनेन अस्माकं गृहं प्रति भगवती लक्ष्मीः एव प्रविष्टा अस्ति इति अवधारणा भवति। तद्वद् ओः अर्थात् महेशस्य एषा मा भवति, नाम लक्ष्मीः भवति इति तत्र उच्यते। तत्र उ मा इति मात्रा तपसे निषिद्धत्वाद्वा आकारान्तादपि टापि टायाम् इति भाष्यप्रयोगात्। अस्तु अस्तु अस्तु। मा शब्दः अत्र मा धातु द्वारा निष्पन्नः इति अवगन्तव्यः। ततः अ, मा धातोः क्विप् इति प्रत्ययं किमपि कृत्वा मा शब्दः साधयितुं शक्यः। एकवारं तत्र लक्ष्मीनामसु कदाचित् अग्रे आगच्छेत्, तथापि कल्पद्रुममपि पश्यामः। मा मा तु बहवः सन्ति। मा शब्दाः तु बहुविधाः वर्तन्ते। अस्तु, कञ्चन एकं पश्यामि। तत्तु भिन्नमस्ति। मा द्वयम् अव्ययम्। त्रयम् इति अव्ययमस्ति। इव द्रष्टव्यम् कः व्युत्पत्तिप्रकारः इति। आम्, कदाचित् अग्रे लक्ष्मीनामसु पृथक्तया मा इति शब्दः आगच्छेत् इति पश्यामः। तर्हि ओः महेशस्य मा उमा मात्रा तपसे निषिद्धत्वाद् वा अस्य अभिप्रायः विचिन्तनीयः। आकारान्तादपि टाप्, नाम मा शब्दः आकारान्तः अत्र गृह्यते, तस्मादपि टाप् प्रत्ययः भवति। भाष्यप्रयोगात् तथा साध्यते, यथा भाष्यकारेण टा कृते टायाम् इति प्रयोगः कृतः अस्ति। अजादित्वाद् वा, नाम अजादिगणे वा एषः शब्दः पठनीयः मा इति, तस्माद् वा टापि सति अत्र तत् मा इति स्त्रीलिङ्गे शब्दः साधनीयः। मा इति शब्दस्य साधने तु उपायाः सन्ति एव। मया उक्तं मा धातोः क्विप् प्रत्ययः यदि क्रियते कर्तृर्थे तर्हि माङ्माने एतादृशाः धातवः वर्तन्ते। कर्तृर्थे क्विप् कृतः, क्विपः सर्वलोपः कृतः, मा इति शब्दः सिद्धः जातः, तथा टापि सति मा इति शब्दः साधयितुं शक्यते। तादृशाः उपायाः बहवः भवितुम् अर्हन्ति। तथापि लक्ष्मीनामसु कदाचित् मा शब्दः अग्रे आगच्छेत् यदि, विस्तरेण तत्रापि चर्चां करिष्यामः। आम्, अग्रे किमस्ति, कात्यायनी इति अस्ति। तत्र किं कथयति, कतस्य अपत्यम्। तर्हि कतशब्दात् गर्गादिभ्यो ञञ् इत्यनेन सूत्रेण ञञ इति प्रत्ययो भवति। काता ञञ।
आदिवृद्धि कात य यस्येति च कात्य इति भवति। कात्य इति ज्ञयन्तात् शब्दात् सर्वत्र लोहितादिकृतन्तेभ्यः इति सूत्रेण ष्फ प्रत्ययः भवति स्त्रियाम्। षित्वात् ङीष् षिद्गौरादिभ्यश्च इत्यनेन ङीष् भवति। अस्तु, कात्य इति साधितं खलु। कात्य ष्फ ष्फ इत्यस्य फ अवशिष्यते। आयने यीनीयः फडगजगां प्रत्यादिनाम् इत्यनेन फकारस्य आयनादेशः। कात्य आयन यस्येति च कात्य आयन कात्यायन इति जायते। ष्फः षित्, अतः षिदन्तलक्षणः ङीष् षिद्गौरादिभ्यश्च इत्यनेन प्रवर्तते, अतः कात्यायन इ। ततः नकारोत्तरवर्गणः अकारस्य लोपः भवति कात्यायनी, विभक्तिकार्ये कृते कात्यायनी इति रूपं सिद्धं भवति इति। तर्हि एषा पार्वती कतस्य कुले जाता अस्ति, अत्र तत्र इतिहासः द्रष्टव्यः। अस्तु, गौरी इत्यपि नाम अस्ति। तर्हि तत्र किमुच्यते? गौरः वर्णः अस्याः। गौरशब्दात् शीतगौरादिभ्यश्च इत्यनेन ङीष् भवति। गौरी गौर इ यस्येति चैत्यादिकं कृत्वा गौरी विभक्तिकार्यं कृत्वा गौरी इति शब्दः सिद्धः भवति इति अस्ति। गौरशब्दः तु अहं चिन्तयामि गुरुशब्दात् सिद्धः वा इति। अतः गुरतेः गुरुते चित्तं यत्र हलश्च इति घञ् नाम गुरुधातोः घञ् प्रत्ययं कृत्वा गौरशब्दः सिद्धः भवति इति उच्यते। अस्तु, वर्णवाचकेषु कदाचित् अग्रे आगच्छति चेत् द्रक्ष्यामः। गौरवर्णविशेषस्तु प्रसिद्धः अस्ति एव। अतः एवं गौरी इति शब्दः साधनीयः। सा गौरवर्णीया अतः कारणात् सा काली अपि अस्ति, तस्याः नाम काली अपि अस्ति। तर्हि तत्र आम्, एवं काली इति नाम एवं रीत्या काली इति शब्दः अपि साधनीयः, परन्तु तत्र वस्तुतः मूलतः कालशब्दः भवति। तत्र एकं सूत्रं वर्तते, अत्र पश्यन्तु, तस्य इङ्गितं किञ्चित् किञ्चित् कृतमस्ति। जानपदकुण्डकोणस्थलभाजनागकाल, तत्र कालशब्दोऽपि अस्ति। कथं समग्रं सूत्रम्? नागकालनीलकुशकामुककवराद् वृत्तिमत्रावगमनाकृतमाणास्थौल्यवर्णनाच्छादनायो विकारमैथुनेच्छा केशवेशेषो इति सुदीर्घं सूत्रं चतुर्थाध्याये वर्तते स्त्रीप्रत्ययप्रकरणे। एतेन कालशब्दात् ङीष् इति प्रत्ययः सिद्धः साध्यते। ततः काल इ काली इति शब्दः तत्र साध्यते। कलसङ्ख्यान इति धातोः णिजन्तात् पचाद्यचं कृत्वा कालशब्दः सिद्धः भवति। अग्रे आगमिष्यति, तदा विस्तरेण चर्चिष्यते। अतः एवं काली शब्दः सिद्धः भवति। ततः किमस्ति? हैमवती, ईश्वरा हैमवती इति अग्रिमं नाम अस्ति पार्वत्याः। तत्र हिमवतः अपत्यम्, हिमः अस्य अस्ति इति हिमवान्, हिमम् अस्य अस्ति हिमवान्, पर्वतविशेषः। तस्य अपत्यं नाम तस्य एषा सन्ततिः अस्ति। अतः हिमवत् शब्दात् तस्यापत्यम् इत्यनेन सूत्रेण अण् प्रत्ययः क्रियते। हिमवत् अण् आदिवृद्धिः, हैमवत् अहैमवत, तदनन्तरम् अण्णन्तलक्षणः ङीप् टिड्ढाणय टिड्ढाण अण् भवति। हैमवत् इ हैमवती इति रूपं सिद्धं भवति इति अत्र अवगन्तव्यम्। ततः किमुक्तम् अग्रे? हैमवती ईश्वरा इति अस्ति खलु। ईष्टे ईश ऐश्वर्ये इति धातोः तदेव पश्यन्तु, स्थेषभः सपि सकसो वरच्, अनेन वर्च प्रत्ययः भवति, ततः टाप् भवति। ईश्वर ईश वर ईश्वर टापि ईश्वरा इति अस्ति। वनिप्रत्ययः अपि भवितुमर्हति, तथा चेत् वनोरच इत्यनेन नकारस्य
रेफादेशापि च ङीप् इत्यपि विधेय इति अन्यः अपि कश्चन प्रकारः उक्तः वर्तते। एकः प्रकारः चेत् पर्याप्तः। एवम् उमायाः इमानि नामानि वर्तन्ते। अन्यानि अपि नामानि सन्ति, तानि वयम् अग्रिमेषु पाठेषु पठिष्यामः। अग्रिमं पद्यं पुरस्कृत्य अद्यतनपाठे कोऽपि प्रश्नः चेत् प्रष्टव्यः। समूहस्थप्रश्नानाम् उत्तरं समूहे दास्यामि। महोदय अत्र काली इति यः शब्दस्य सः अपि महोदय वर्णविशेषे। हा, वक्तुं शक्यते वर्णविशेषार्थे। तत्र नो चेत् महोदय कस्य को अर्थः महोदय यदि वर्णविशेष न वयं स्वीकुर्मः। एककौमुद्यामत्र नागी स्थूल एकक्षणं स्थलभाज नागकाल नागी स्थूल चेत् एकस्मिन् पक्षे महोदय वयं गौरी इति उच्यते, न सा अन्यस्मिन् तु पक्षे काली। तस्याः तु भिन्नभिन्नप्रसङ्गे भिन्नभिन्नवर्णः जायते। सा तु बहु डेञ्जरस् अस्ति राक्षसानां कृते। तदा सा काली भवति, न त्यजति। भवान् यदि गृहस्थः तर्हि किञ्चित् किञ्चित् अनुभवः स्यात् भवतः। हासाय वदामि। तत्र उक्तं, हा, कौमुदीं दर्शयामि अत्र पश्य। अत्र जानपद जानपद अत्र, हा, अत्र अस्ति पश्यतु। गोणी स्थूली नागी नागा, ततः आगच्छतु अत्र आगच्छतु काली वर्णश्चेत् कालान्या। हम्म, हम्म। हा, अत्र वर्णवाचकत्वेन एव तत्र एकक्षणम् उत्तरप्रसङ्गः, हा, वर्णादनुदात्तातोपधातो न। यत्र वर्णात् एतस्य अनुवृत्तिः अस्ति खलु, नास्ति वा? अस्तु, तर्हि किम्, एकवारम् अर्थमेव विचारयामः। काशिका जनवद एकादश प्रातिपदिक एकादश वृत्त्यादिषु अर्थेषु, अच्छा अच्छा अच्छा, अस्तु अस्तु, यथा संख्यासम्बन्धः भवति पश्यतु। जान फस्ट्, पद द्वितीयं, कुण्ड तृतीयं, गोण चतुर्थं, स्थल पंचमं, भाज षष्ठम, नाग सप्तमम, काल अष्टमम। ठीक है जी। आठवां है काल, याद रखना। नीलकुररात् एतावत्पर्यन्तम् एकं पदमस्ति। द्वितीयं पदं पश्यतु, तत्र प्रथमः अर्थः वृत्ति, द्वितीयः अर्थः अमत्र, तृतीयः वपन, चतुर्थः कृत्रिम, पंचमः शाण, षष्ठः स्थौल्य, सप्तमः वर्ण। वर्ण, अरे काल काल कौन सा बोला मैंने, सातवां अथवा? अष्ट महोदय। न न तर्हि नाग इत्यस्य वर्ण इति आगच्छति वा? तथा न तथा न स्यात्, तथा न, गणने दोषः जातः। जानपद इति एकमेव अस्ति। जानपद हम्म। इति द्वयं नास्ति, जानपद इति एकमेव अस्ति। तर्हि काल आगतः सप्तमे स्थाने, अतः अत्र अर्थः आगतः सप्तमे स्थाने कः, वर्ण। सम्यक्। अतः कालशब्दात् ङीष् वर्णार्थे गम्यमाने भविष्यति। सम्यक, काले रंग की जब हो जाती है पार्वती राक्षसों का नाश करने के लिए, तो वो काली कहलाती है। यदा काल का का का, का वर्णार्थः न, तदा ङीष् न भवति, तदा तु टाबेव भवति। अत एव तत्र उक्तं काला अन्या। पश्यतु, पाणिनिः पाणिनिना सर्वं जगत् स्पृष्टं। हम्म? तत्रापि कौमुदी तु अत्यन्तं सरला भवति। अस्तु, तर्हि वर्णवाचकत्वमेव तत्र ग्राह्यम्। न च एवं शङ्कनीयं, सा गौरी सा काली, तदर्थं भवतः अपि अनुभवः अस्ति। अतः तद् न, तद् हासाय वदामि। वो तो चाहे पति है वो भी कभी काला हो जाता, कभी गोरा हो जाता है। अतः यथा पत्युः स्वभावः भवति तद्वत् तर्हि पत्नी अपि कदाचित् काली भवति, कदाचित् गोरी भवति। अस्तु अस्तु। पार्वत्याः अपि बहवः तादृशाः विषयाः प्रवर्तन्ते खलु पुराणेषु।
हम्म। अस्तु। अन्यत् अन्यः प्रश्नः? महोदय अन्तिमम् ईश्वर अस्ति नो चेत् महोदय ईश्वरी। ईश्वरा रा रा रा। ईश्वरी यत्र अस्ति तत्र तु पुंयोगः ङीष्, ईश्वरस्य पत्नी ईश्वरी। यत्र स्वयमेव तस्याः ऐश्वर्यम् अस्ति, तत्र तु सा ईश्वरा इति ताप्। अस्तु अस्तु महोदय एकः अन्यः प्रश्नः महोदय यदि वयं भूति इति वदामः तत्र महोदय ये सर्वे अर्थाः सन्ति सर्वेषाम् अर्थानां ग्रहणं किन्तु यदि अहं विभूति इति वदामः तत्र महोदय अष्टसिद्धि इति अर्थस्य एव ग्रहणम् एवं न महोदय। इति वक्तुं शक्यते। परन्तु भूतिशब्दः सिद्ध्यर्थोऽपि अस्ति, अन्येषु आम् अर्थेषु अपि भवति आम् इति आम् विवेकः। आम् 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 धन्यवादः महोदय। हा। अन्यः कोऽपि प्रश्नः मान्यः? अस्तु तर्हि मङ्गलाचरणम्। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणा सेव्यतामक्षयो धीराः सर्षिये चामृताय च। एवञ्च पञ्चत्रिंश एष पाठः अमरकोशस्य प्रथमकाण्डस्य स्वर्गवर्गस्य अस्माकं कर्मे प्रवृत्तः। अग्रिमपाठे अग्रिमं पद्यमादाय पुनरुपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।